अस्य श्रीरुद्रकवचस्तोत्रं महामन्त्रस्य दूर्वासरीष्ये अनुष्टुप् त्र्यम्बकरुद्रो देवता ह्रां बीजं श्रीं शक्ति ह्रीकिलाकं मम मनसो अभीष्टसिद्ध्यर्थे जपे विनियोगः ह्रामित्यादि षड्बीजय शराङ्गन्यासः ध्यानं शान्तं पद्मासनस्थं शशिधरं मुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे महत्तं नागं पाशं च घण्टां प्रलयहुता गङ्क्षं वामभागे ननालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि। दूर्वासा उवाच प्रणम्य शिरसा देवं स्वयंभुं परमेश्वरम् एकं सर्वगतं देवं सर्वदेवमयं विभुम् रुद्रो मे अग्रतः पातु पार्श्वो हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहतः नेत्रयोस्त्र्यम्बक पातु मुखं पातु महेश्वर कर्णयो पातु मे शम्भु नासिकायां सदाशिवः वागीश पातु मे जिह्वाम् ओष्ठौ पात्वं विकापति श्रीकण्ठः पातु मे ग्रीवां बाहु चैव पिनाकधृत् हृदयं मे महादेव ईश्वरो व्यात्स्नन्तरम् नाभिं कटिं च वक्षश्च पातु सर्वम् उमापतिः बाहुमध्यान्तरं चैव सूक्ष्मरूप सदाशिवः स्वरं रक्षतु मे ईश्वर गात्राणि च यथाक्रमम् वज्रं च शक्तिदं च पाशां कुशधरं तथा गण्डशूलधरान्नित्यं रक्षतु त्रिदशेश्वरः प्रस्थानेषु पदे चैव वृक्षमूले नदीतटे सन्ध्यायां राजभवने विरूपाक्षस्तु पातु माम् शीतोष्णादथ कालेषु तुहिनद्रुमकण्टकेन मुष्ये समे मार्गे त्राहि मां वृषभध्वजा इत्येतद् रुद्रकवचं पवित्रं पापनाशनं महादेवप्रसादेन दुरोवासमुनिकल्पितम् समाख्यातं समासेन न भयं तेनाविद्यते प्राप्नोति परमारोग्यं पुण्यमायुष्यवर्धनम् विद्यार्थी लभते विद्यां धनार्थी लभते धनं कन्यार्थी लभते कन्यां न भयविन्दते क्वचित्ते अपुत्रो लभते पुत्रं मोक्षार्थी मोक्षमाप्नोयात् त्राहि महादेव त्राहि त्राहि त्रयीमय त्राहि मां पार्वतीनाथ त्राहि
दिव्यास्त्रं त्रिशूलं रुद्रामेव च नमस्कारोमि देवेश त्राहि मां जगदीश्वर शत्रुमध्ये सभामध्ये ग्राममध्ये गृहान्तरे गमनागमने चैह त्राहि मां भक्तवत्सला तं चित्मामधितश्चैह तं बुद्धिस्तृं पराय